इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। जम्मूकश्मीरे अद्य जम्मूक्षेत्रस्य रामबनमण्डलस्य सेरी बागना क्षेत्रे मेघस्फोटनेन न्यूनातिन्यूनं 3 जनाः मृत्युमुपगताः। आरबीआई प्रमुखेन संजय मल्होत्रा इत्यनेन उक्तं यत् भारतस्य विदेशी विनिमय आपणानि विगतेषु 4 वर्षेषु द्विगुणितानि जातानि। अमेरिकीय उपराष्ट्रपतिः जेम्स डेविड वेन्स श्वः भारतस्य 4 दिवसीय आधिकारिक यात्रार्थं नवदिल्लीम् आगमिष्यति। देशस्य विभिन्नेभ्यो भागेभ्यः विदेशेभ्यः च ईस्टर उत्सवः आमान्यते। दिवसस्यास्य निमित्तं गिरिजाघर इत्येतेषु स्थलेषु विशेष प्रार्थना सभाः आयोजिताः सन्ति। अपि च अमेरिकादेशस्य शिकागो नगरे आयोक्ष्यमाणे स्क्वाश क्रीडायां भारतस्य वीर चोडरानी अनाहत सिंहौ च 25-अधिक-2000 विश्व चैंपियनशिप इत्यस्याः स्पर्धायाः अर्हतां समर्जितवन्तौ। अथ वार्ताः विस्तरेण। जम्मूकश्मीरे अद्य जम्मूक्षेत्रस्य रामबनमण्डलस्य सेरी बागना क्षेत्रे मेघस्फोटनेन न्यूनातिन्यूनं 3 जनाः मृत्युमुपगताः। रामबनक्षेत्रे गतरात्रौ तीव्र हिमपातः, बहुविध भूस्खलनं, तीव्र वायुः प्रवाहः च अभवन्। अद्य प्रातः काले मण्डलस्य धरमकुण्ड ग्रामे प्रचण्ड वृष्ट्या जलप्लावेन प्रायः 100 जनाः उद्धारिताः। क्षेत्रे प्रतिकूल ऋतोः कारणेन ग्रामे 40 आवासगृहाणि क्षतिग्रस्तानि अभवन्। आकाशवाण्याः सह चर्चायाम् उपायुक्तेन बसीर उल हक चौधरी इत्यनेन उक्तं यत् नदीनां जलस्रोतानाम् अतिप्रवाहस्य कारणेन जलाप्लवेन कारणेन अनेकानि वाहनानि प्रभावितानि। काफी जगहों पे क्लाउड बस्टिंग हुई हमारी, जिसमें काफी ज्यादा मलबा डबरी जो है वो हमारा टाउन जो रामबन मेन टाउन है उसमें आ गया। हमारी जो हाईवे है उसमें काफी जगहों पे जो है वो बहुत बड़ी बड़ी लैंडस्लाइड हो गई और कुछ एरियाज में जो है पानी का लेवल बढ़ने की वजह से जो है वो घरों को भी काफी डैमेज हुआ। कुछ घर जो है वो कम्प्लीटली वॉश आउट हो गए। उसी के साथ साथ अभी तक जो है वो जानी नुकसान जो है वो 3 हुए, जिसमें 2 बच्चे और एक एजड आदमी थे, जिनको हमने डेड बॉडीज को रिट्रीव कर लिया और आखिरी रस्मात के लिए उनके घर वाले थे उनको दे दिया गया है। उसके बाद जो है बाकी कहीं पे भी जो है वो जान नुकसान नहीं हुआ है। रामबन मंडल प्रशासनेन जिला नियंत्रण कक्षस्य आपत दूरभाष संख्यापि प्रसारितास्ति। संख्या अस्ति 019982 295500। अपरतः 01998 266 तत्रैव केन्द्रीय मंत्री डॉक्टर जितेन्द्र सिंह, जम्मू कश्मीरस्य मुख्यमंत्री उमर अब्दुल्ला च अस्यां घटनायां प्राणहानि विषये दुःखं प्रकटितवन्तौ। केन्द्रीय मंत्री सामाजिकान्तर्जालीय सन्देशे अवदत् सः मण्डलस्य उपायुक्तेन सह नित्यं सम्पर्के अस्ति। सः अवदत् यत् आर्थिकादिकं सर्वविधं सहायताः प्रदत्ताः भविष्यन्ति। सामाजिक माध्यमेषु गत्वा जम्मू कश्मीरस्य मुख्यमंत्री अवदत् यत् सः दिने जीर्णोद्धारस्य उद्धारस्य च कार्याणां समीक्षां करिष्यति। आरबीआई प्रमुखेन संजय मल्होत्रा इत्यनेन उक्तं यत् भारतस्य विदेशी विनिमयापणानि विगतेषु 4 वर्षेषु द्विगुणितानि जातानि। बालीदेशे FIMMDA PDAI इत्यस्य वार्षिकोत्सवावसरे सः प्रोक्तवान् यत् भारतस्य वित्तीयापणानि आर्थिक विकासं संवर्धयितुं गतिशीलरूपेण विकसितानि जातानि। यस्मिन् 20-अधिक-2000 वर्षे वैदेशिक मुद्रापणं $32 बिलियन मितात् द्विगुणीभूय 24-अधिक-2000 वर्षं यावत् $60 बिलियन मितं सञ्जातम् अस्ति। मल्होत्रावर्येण अपि उक्तं यत् भारतीय विपणिषु पारदर्शितायाः स्तरः विश्वस्य सर्वोत्तमः वर्तते। प्रधानमंत्री नरेन्द्र मोदी सऊदी अरब देशस्य 2 दिवसीय यात्रायां मंगलवासरे जेद्दाह नगरं सम्प्राप्स्यति, यत् 4 दशकेषु भारतीय नेतॄणां सऊदी अरबस्य वाणिज्यिक केन्द्रस्य प्रथमा यात्रा अस्ति। एषा उच्चस्तरीय यात्रा भारत सऊदी सम्बन्धानां सामान्यारम्भात् आर्थिक रक्षा सांस्कृतिक आयामेषु विस्तृत रणनीतिक सहभागित्वं यावत् उल्लेखनीय परिवर्तनं प्रकाशयति। प्रधानमन्त्रिणः आगामी यात्रायाः महत्त्वस्य विषये प्रवदन् सऊदी अरब देशे भारतीय राजदूतः सुहेल एजाज खानः उक्तवान् यत् एषा महत्त्वपूर्णा यात्रा अस्ति, यस्य उद्देश्यं द्वयोः देशयोः सामरिक सहभागितां संवर्धनम् इति वर्तते। अमेरिकी उपराष्ट्रपति जेम्स डेविड वेन्स श्वः भारतस्य 4 दिवसीय आधिकारिक यात्रार्थं नवदिल्लीम् आगमिष्यति।
तेन सममेव अमेरिकादेशस्य बहवः वरिष्ठाधिकारिणः चापि सहभूताः भविष्यन्ति। भारतं प्रति उपराष्ट्रपतेः वैनस्य एषा प्रथमा यात्रा वर्तते। श्वः सः प्रधानमन्त्रिणा नरेन्द्रमोदिना सह मेलनं करिष्यति। उपराष्ट्रपतिः वैनः तस्य प्रतिनिधिमण्डलस्य सदस्याः च नवदिल्ल्याम् अन्येषु कार्यक्रमेषु अपि भागग्रहणं करिष्यन्ति। अमेरिकादेशं प्रति प्रत्यागमनात् पूर्वं सः जयपुर आग्रा नगर्योः भ्रमणमपि करिष्यति। विदेशमन्त्रालयेन उक्तं यत् एषा यात्रा उभयोः देशयोः द्विपक्षीय सम्बन्धानां प्रगतेः समीक्षां कर्तुम् अवसरं प्रदास्यति। ईशामसीहस्य गुड फ्राइडे इत्यस्मिन् दिने कैल्वरी नगरे तस्य क्रूस इत्यस्मिन् स्थापनेन मृत्योः अनन्तरं पुनरुत्थानम् अभवत्। देशस्य विभिन्नेभ्यः भागेभ्यः विदेशेभ्यः च ईस्टर उत्सवस्य सूचनाः प्राप्ताः सन्ति। दिवसस्यास्य निमित्तं गिरिजाघर इत्येतेषु स्थलेषु विशेष प्रार्थनासभाः आयोजिताः सन्ति। केरलराज्ये सहस्राणि यावत् जनाः अस्य उत्सवस्य आयोजने एकत्रिताः सन्ति। बिशपाः, वरिष्ठाः पादरीः इत्येताः च विभिन्नेषु पूजास्थलेषु ईस्टर मास समारोहस्य नेतृत्वं कृतवन्तः। जनान् शान्तिपूर्वकं स्थातुं, समाजे वञ्चितानां कृते विचारं कर्तुं च आग्रहं कृतवन्तः। उत्सवः मानवजातेः हिताय ईशामसीहेन व्यतीतानां दुःखानां त्यागस्य, प्रार्थनायाः, चिन्तनस्य च एकस्य ऋतोः समाप्तेः संकेतं प्रददाति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय जनता पार्टी इति दलेन वक्फ संशोधन अधिनियमस्य लाभानां विषये जनान् जागरूकान् कर्तुं वक्फ सुधार जनजागरण अभियान इत्याख्यम् एकं राष्ट्रव्यापि अभियानम् अद्य समारब्धम्। अभियानमिदं मई मासस्य 5 दिनाङ्कं यावत् प्रचलिष्यति। अस्य अभियानस्यान्तर्गतं भाजपादलस्य नेतारः, कार्यकर्तारश्च मुस्लिम समुदायस्य जनैः सह मेलनं विधास्यन्ति। सममेव संशोधित अधिनियमानां विषये तान् जागरूकान् अपि करिष्यन्ति। इतः पूर्वं भाजपादलाध्यक्षः जगत्प्रकाश नड्डा विपक्षेषु दलेषु वोट बैंक इत्यस्य राजनीतिं कर्तुं संशोधित विधेः प्रावधानमालक्ष्य मुस्लिम जनेषु भ्रन्तेरुत्पादनस्य आरोपम् आरोपितवान् आसीत्। दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता अद्य राष्ट्रिय राजधान्याः बुराड़ी क्षेत्रात् 11 यावत् GPS युतानां जलवाहक वाहनानां हरितध्वजं प्रदर्शितवती। एतै वाहने तेषु क्षेत्रेषु जलापूर्तिं भविष्यति यत्र जलस्य अतिन्यूनता दृश्यते अथवा यत्र नलिका माध्यमेन जलापूर्तिम् असम्भवमेव। कार्यक्रमावधौ सुश्री गुप्ता इत्यनया साकं दिल्ली सर्वकारस्य मन्त्रिणः, नगरस्य सांसदापि उपस्थिताः आसन्। कार्यक्रमं समम्बोधयन्त्या मुख्यमन्त्रिणा प्रोक्तं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे दिल्ली सर्वकारः राष्ट्रिय राजधान्याः विकासाय पूर्ण पारदर्शितां संस्थापयिष्यति। नरेंद्र मोदी जी के नेतृत्व वाली दिल्ली की नई सरकार पूरी तरीके से पारदर्शी और सुगम जल आपूर्ति के लिए संकल्पित है। जो दिल्ली में 1111 टैंकर्स भेजे जा रहे हैं, अब से हर एक टैंकर पे GPS सिस्टम का लगना, ताकि उसकी पूरी की पूरी ट्रैक रिकॉर्ड ध्यान में आए। ये पूरे सिस्टम को ट्रांसपेरेंट बनाने के लिए, भ्रष्टाचार मुक्त बनाने के लिए मुझे लगता है कि दिल्ली की जनता के लिए एक बहुत बड़ा कदम है। स्क्वाश क्रीडायां भारतस्य वीरचोटरानी अनाहत सिंहौ च 25,200 विश्व चैम्पियनशिप इत्यस्याः स्पर्धायाः अर्हतां समर्जितवन्तौ, यत् आगामी मासे अमेरिकादेशस्य शिकागो नगरे भविष्यति। अधुना विश्व चैम्पियनशिप इत्यस्याः क्रीडायाः पुरुषैकलस्पर्धायां कुल 4 भारतीयक्रीडकाः वीरचोटरानी, रमितटण्डनः, अभयसिंहः, बेलावन सेन्थिला च भागं स्वीकरिष्यन्ति। तत्रैव महिलावर्गे अनाहतः प्रथमे विश्व चैम्पियनशिप क्रीडायां भागं भजिष्यति। IPL क्रिकेट स्पर्धा मालिकायां पंजाब किंग्स दलेन 6 क्रीडकानां हानिपुरस्सरं पंजाब किंग्स दलेन 48,100 धावनाङ्कानां लक्ष्यं रॉयल चैलेंजर्स बेंगलुरु दलस्य सम्मुखे स्थापितम्। तत्रैव सायं 7:30 मुम्बय्याः वानखेड़े क्रीडाङ्गणे मुम्बई इंडियंस दलं चेन्नई सुपर किंग्स दलेन सह स्पर्धिष्यते। इति वार्ताः।